నమస్తే, నేను మీ కుప్ప పద్మిని. ఇన్నాళ్ళు మీ సపోర్ట్ ని నాకు అందిస్తూ, మీ ప్రేమని నాకు అందిస్తున్న ప్రతి ఒక్కరికి కృతజ్ఞతలు. ఇప్పుడు చూడబోతున్న ఈ వీడియో కూడా ఖచ్చితంగా మీకు ఉపయోగపడుతుంది. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసి మీ ఇష్టాన్ని అలాగే మీ సపోర్ట్ ని నాకు అందించండి. అలాగే ఈ వీడియో పట్ల మీ అభిప్రాయాన్ని కామెంట్ సెక్షన్ లో కామెంట్ చేసి నాకు తెలియజేయండి. నమస్తే. तस्मात् शिवं मे स्यादतः शान्तिं प्रयच्छ मे। सोमेन सह राज्ञाः यस्मै करोति ब्राह्मणस्तगो राजन् पारयामसि। కరెక్ట్గా 37 అయిందండి. 37 ప్రశాంతంగా బయటకు विजयी भव दिग्विजयी भव श्रीमदकण्ठा श्री विजयी भव। जय विजयी भव दिग्विजयी भव श्रीमदकण्ठा श्री विजयी भव। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम
తిప్పి వేయాలా శ్రీమత్ పయోనిధినికేతన చక్రపాణే భోగీంద్ర భోగమనిరాజ పుణ్యమూర్తే పయోనిధినికేతన చక్రపాణే భోగీంద్ర భోగమనిరాజ పుణ్యమూర్తే योगीश शाश्वत सद्गुणसागरति लक्ष्मी नृसिंह ममदेहि करावलम्बनम् ब्रह्मेन्द्र रुद्रमनुदत्त किरीट कोटि संगठितांग कमलामलकांतिकांत लक्ष्मी लसत्कुच चारोर्भराज हंस लक्ष्मी नृसिंह ममदेहि करावलम्बनम् వేసి అప్లికర్ दक्षिणे गुरुनानं किरीटिनं सुखासेनं पत्नी पुत्र परिवार समेतं गृहमण्डले प्रविष्टमस्मिन् अधिकरणे सूर्यग्रहस्य उत्तरदिग्भागे दीर्घ चतुरश्राकारमण्डले स्थापित प्रभुप्रतिमारूपेण बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि शुक्राय नमः ओम शुक्रारिष्टेन संप्राप्ते शुक्रपूजां चकारयेत् शुक्रध्यानं प्रवक्ष्यामि कलत्रपीडयेत् शनिध्यानं प्रवक्ष्यामि प्राणपीडोपशान्तये ओम शमज्ञरज्ञभिस्करच्छन्नस्तपतु सूर्यः संवादो धात्मरपापश्रुतः ओम भूर्भुवस्सुवः अधिदेवता प्रत्यधिदेवता सहित शनैश्चरग्रहे आगच्छ ओम इंद्रं दो विश्वतस्परिह ओम वास्तो ओष्पदे प्रतिजानी यस्मात् स्वावेशो अनमीवो भवानः यद्वेमहे प्रतिदन्नो जुषस्वशब्दये दिद्विपदे शञ्चतुष्पदे ओम भूर्भुवस्सुवः वास्तुपुरुषमावाहयामि स्थापयामि पूजयामि वास्तो ओष्पदे षट्मजा सगोसदा ते सक्षेमहिर्मजा धातुमत्याः आवह क्षेमवामहे दिने इंद्रं दो विश्वतस्परिह वामहे दिनेभ्यः अस्माकमस्तु केवलः प्राग्दिग्भागे शची देवी समेतम् इन्द्रं दिक्पालकमावाहयामि स्थापयामि पूजयामि अग्निन्दोतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुकृतम् आग्नेयदिग्भागे साधनानि कुर्वन्तु परशिवः वास्तुदेवास्तु सर्वेषां वास्तुदेवं वरसुधाधौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां सर्गोषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात् परकलां श्रीचक्रसञ्चारिणीं वास्तुपुरुषादिभ्यो नमः ध्यायामि। शुभिकेशिर आरोह शोभयन्ते मुखं मम मुखो हि मम शोभय भूयागुं सञ्जभयं गुरु यामाहरजमग्निश्रद्धायै कामायाङ्यै इमां तामपि नह्येऽहं भगेन सह वर्चसा सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु। नमः सत्यनारायणस्वामिने नमः गृहदेवताभ्यो नमः वल्लीदेवसेना समेत श्री सुब्रह्मण्येश्वराय नमः अधिदेवता प्रत्यधिदेवता सहितादित्यादि नवग्रह सहित श्री वास्तुपुरुषाय नमः गायत्री देव्यै नमः पूजान्ते उत्तरनीराजनं
दर्शयामि नीराजनानन्तरं शुद्धाचमनीयो समर्पयामि नमः पार्वतीपतये हर हर महादेव गोविन्द अंतरिक्षगो शांतं तद्वायुना शांतं तन्मे शुचगो शमयतु यो शांता हारित्येन शांता सा मे शांता शुचगो शमयतु पृथिवी शांति नारायण ते नमो नमो नारायण ते नमो नमो भव नारद सन्नुत नमो नमो नारायण ते नमो नमो मुरहर गरुड़ गमन पंकजनाभ गरुड़ गमन पंकजनाभ परम पुरुष भगवंत विमोचन परम पुरुष भगवंत विमोचन मृदगद शरीर नमो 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 नर मृग शरीर नमो नमो कुल भगवद रूप आदिदेव सकलाकुल प्रवहन रूप वेदोधर तिरुवेंकटनायक वेदोधर तिरुवेंकट भव नारद सन्नुत नमो नमो नारायण ते नमो नमो वेंकटरमण गोविंद पूर्ण पश्चात पूर्ण पुरस्तात् मध्यतः पौर्णमासीति गाया तस्यां देवाधिसंवसन्तः उत्तमेन नागयमादयन्तां पुत्री सुवर्चा युवतिः सजोषाः शुभिकेशिर आरोह शोभयन्ते मुखं मम मुखो हिमम शोभय भूयाहुं संजभयं गुरु यामाहरजमग्नि श्रद्धायै कामायाङ्यै इमान् तामपि नह्येऽहं भगेन सह वर्चसा सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु रमा सत्यनारायण स्वामिने नमः गृहदेवताभ्यो नमः वल्लीदेवसेना समेत श्री सुब्रह्मण्येश्वराय नमः अधिदेवता प्रत्यधिदेवता सहितादित्यादि नवग्रह सहित श्री वास्तुपुरुषाय नमः गायत्री देव्यै नमः पूजान्ते उत्तरनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयो समर्पयामि नमः पार्वतीपतये हर हर महादेव गोविन्द प्रोक्षदीयत्सन्निधमान्येन प्रोक्षदितेन मोदस्तेन मेध्यस्तेन प्रोक्षिणः ओम शांति शांति शान्तिः यो वैदां ब्रह्मणो वेदामुदेनामृतां पुरीं तस्मै ब्रह्म च कीर्तिं प्रतिममेव शतात्मानं भवति शतमनन्तं भवति शतमै
ऐश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुर्ग्ने हविषाजशानामृतप्रतीको धृतयो विरेधे धृतं वीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतादिमं पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया पशुभिर्मित्रमेर्जायते स्यैवं विदुषो ऋते तेन प्राचीन दिशं जयति तन्दक्षिणादर्भन्ति दक्षिणदिग्भागे नमो देवताय प्रसादात् आयुष्यादिवर्धनमश्नुते तेन दक्षिणादिशं जयति तं प्रत्युञ्चमावर्तयन्ति प्रतीचीदिग्भागे वरुणो देवता प्रसादात् पुत्रपौत्रादिवर्धनमश्नुते तेन प्रतीचीदिशं जयति तं प्रतीचीदिग्भाग्योपावहन्ति उदीचीदिग्भागे कुबेरो देवता कुबेरो प्रसादात् धान्यादिवर्धनमश्नुते तेनो दीचीदिशं जयति